अस्मायदु प्रतवदे तुराय प्रयोहन्यस्तोमम् माहीनाय विशेषमायाद्धीगवो हरिन्द्राय ब्रह्माणि राततमा अस्मायदु प्रयायिव प्रयम् शिवराम्याम् घोषमवाधेः सुभृक्ति इन्द्राय हृदामनसा मनीषा प्रत्वाय पत्ये धियो मर्जयन्ता अस्माय सत्यमुपमम् स्पर्शाम्भराम्याम् घोषमहास्येन मह्यष्ठमक्षरोक्तिभिर्मतीनाम् सोवृत्तिभिः सूरिम् वा वृद्ध्यै अस्माय दुस्तोमम् संहीनो विरथन्नतष्टेव तत्सीनाय गिरश्च गिर्वाहसे सुवृत्तीन्द्राय विश्वमिन्वम् मेधीराय अस्माय सप्तिमिव श्रवस्येन्द्रायार्कम् जुह्वा आसमञ्जे वीरन्दानौकसम्बन्धद्भिः पुराम् गोर्तश्रवसम् धर्माणम् अस्माय दुत्तष्टादक्षद्वज्रम् स्वपस्तमम् पर्या आमृणाय वृद्धस्य चिद्विदतेन मर्म तुजन्नीशानस्तु जताकीजेधाः अस्येदु मातुः सवनेषु सद्यो महः पितुम्ब विवाञ्छारवन्नाः मुषाय विष्णः पचतम् सहीयान् विध्यद्वराहम् तिरो अद्रिमस्ताः अस्माय रुग्नाश्चिद्देवपत्नीरिन्द्रायार्कमधिगत्य ऊः परिद्यावाः पृथिवीलभ्रगुर्वीणास्य देव हिमानम् परिष्टः अस्येदेव प्ररीरिचेमहित्वम् दिवस्पृथिव्याः पर्यन्तरिक्षात् स्वरालिन्द्रोदमा विश्वगोर्तस्वरिरमत्रोपवक्षेरणाय अस्येदेव शवसा सुषन्दम् विवृष्टन् वज्रेण वृत्रमिन्द्राः दानौ राण अवनीरमुञ्चदभिश्रवो दावने सचेताः अस्येदु क्लेशसारम् तसिंहवः पर्यद्वज्रेण सीमयच्छत् ईशानगन्धासुरेदशस्यन्तुर्वीतदे गाधन्तुर्वणिः अस्मायु प्रभरातूतू जानो वृत्राद वज्रमीशानः केदाः घोर्णपर्व विरदातिरश्चेश्चन्नन्नाम् शराम् च रथ्यैः अस्येदु प्रब्रूहि पूर्व्याणि तुरस्य कर्माणि रम्य उक्थैः युधे यदिष्टान आयुधान् मृगायमानो निरीणातिशत्रून् अस्येदुभिजा गिरजश्च दृष्टात्यावाः च भूमाः जनुषस्तु जेते उपोः वेनस्य जोगोवानमोणिम् सद्यो भूवद्वीर्याः जनोधाः अस्मादिदुर्धरोदाय्येषामेको यद्वव्रे भूरेरीशानः प्रैतशम् सूर्येः पस्प्रधानम् सौवश्मे सुष्मीमावदिन्द्राः एवाते हारियोजनासु व्यक्तीन्द्रब्रह्माणि गोतमासो अक्रन् ऐषो विश्वपेशसंधिगन्धा प्रातर्मक्षूधियावसुद्यगम्यात् ययेकयुद्धम् यश्चर्षणीनामिन्द्रम् तङ्गेर्भिरभ्यर्चाभिः यः पच्येते वृषभो वृष्ण्यावान् सत्यः सत्त्वाः कुर्वाजः सहस्वान् तमो नः पूर्वेः पितरो न वक्वाः सप्त विप्रासो अभिवाजयन्तः नक्षत्राभम् ततूरिम् पर्वतेष्ठामद्रोघवाचम् मतिभिश्चविष्ठम् तमीमह इन्द्रमश्च राजः पूर्वीरस्य नृपतः पुरुक्षोः यो अस्क्रेधो युरजरस्पर्भान्तमाभारहरिवो मादयध्यैः तन्नो विवोचो यदि ते पुराजित्यरितार आनशः सुम्नमिन्द्र कस्ते भागः किम् वजो दुद्रखिद्धः पुरुहूतपुरुवसो सुरघ्नः तम् पृच्छन्ति वज्रहस्तम् रथेष्ठामिन्द्रम् वेपि वक्परीयस्य नूगीः तु विग्राभम् तु विकूर्म्यम् रभोदाङ्गातुमीशे रक्षते तुम्रमछ अयाहत्यम् मायया वावृधानम् मानो जुवाः स्वतवः पर्वतेन
अच्युताचिद्विलिता स्वोजो रुजो विधृष्टा दृढता विरक्ष्यन् तम्बोधिजानम् यस्याशविष्ठम् रत्नम् प्रत्नयवत्पादितम् सायध्यैः स नो वक्षतनिमानः सुवर्णेन्द्रो विश्वान्यति दुर्गाणि आजनाय दृक्पणे पार्थीवानि दिव्यानि दीपयोऽन्तरिक्षा तवाः वृषन् विश्वतः शोचिषा तान् ब्रह्मद्विषेशोजरक्षामय पश्चात् भवोजनस्य दिव्यस्य राजा पार्थिवस्य जगतस्त्वेष चन्द्रक विश्ववज्रम् दक्षिण इन्द्रहस्ते विश्वा अजुर्यदयते विमायाः आसंयतमिन्द्रणः स्वस्तिम् शत्रुतोरिजाद बृहतीम वृद्धाम् यया दासान्यार्याणि वृद्धाकरो वज्रम् सुतुकानाहूषाणि शनोः नियुद्भ्यः पुरुहूतवेधो विश्ववाराभिरागहि प्रयज्यो नया अदेवो वरतेन देव आभिर्याहि यूयमामद्र्यद्रिय यस्तिग्मशृङ्गो वृषभो न भीमजेकः कृष्टिश्चावदति विश्वाः यः शश्वतो अदाशुषो गयश्च प्रयन्तासि सुष्मीतराय वेदाः त्वम् हत्यदिन्द्रकुत्समावः शुश्रूषमाणस्तम् वा समर्ये दासम् यच्छुष्टम् कुजवन्यस्मारम्भज आर्जुनेयाय शिक्षन् त्वम् धृष्णो धृषता वीतहव्यम् प्रावो विश्वाभिरोतिभिः सुदासम् प्रवोरोकुत्स्यम् धृतदस्यमावक्षेत्रशासावृत्रहत्येषु तन्नृभन्रमणो देववीतौ भूरीणि वृत्ता हर्यश्वहंसि त्वन्निदस्मिम् चुमूढिम् ध्वनिम् चास्वापयोदभीताने सुहन्तो तवच्च होत्राणि वज्रहस्ततानि न वयत्पुरो नवतिम् च सद्यः विवेशनेश तत मा विवेशिनहम् च वृत्तन्नमूचि बुदाहन् सनातातदिन्द्र भोजनानि रातहम् जायदासुरे सुदासे वृष्णेते हरिवृषणाजुनज्ञव्यन्त ब्रह्माणि पुरुषाकवाजम् माते अस्याम् सहसावन्परिष्टावघाज भूमहरिवः परादै रायस्वनो वृकेभिर्वरोधैस्तव प्रियासः सूरिषु स्याम प्रियाधयुक्ते मघवन्नभिष्टो नरो मदेव शरणे सखाजः निरुपशन्निरात्मम् शिशेह्यति चिग्वाय शंसस्यम् करिष्यन् सद्यश्चिन्नुते मघवन्नभिष्टो नरश्चम् सन्त्युक्थशास उक्था एते हवेभिर्विपाणि प्रदाशन्नस्मान् व्रीणीष्वयुज्याय तस्मै एते स्तोमाः नरान् ऋतमयतुभ्यमस्मद्यम् चोदतो मघानि तेषामिन्द्रवृत्रहत्ये शिवो भूः सकाजशूरोभिता च नृणाम् नो इन्द्रशोरस्तव मानभूति ब्रह्मजूतस्तन्वावृधस्व उपनो वाजान्निमेष्युपस्तीन्यूयम् पातस्वस्तिभिः सदा नः आयाहि सुशोभाहित इन्द्र सोमम् पिबायिमम् एदम् वरेः सदो मम आत्वा ब्रह्मयुजा हरिवहतामिन्द्रकेशिनाः उपब्रह्माणि न शृणु ब्रह्माणस्त्वा वयम् युजासो ममामिन्द्रशोभिनाः सुतावन्तो हवामहे इन्द्रमिद्गाथिनो बृहदिन्द्रमर्त्यभिरक्षिणाः इन्द्रम् वाणीरनूषत इन्द्रैर्धर्योऽस्त च सम्मिश्र आवचो युजाः इन्द्रो वज्रीरन्यजाः इन्द्रो दीर्घाय चक्षस आसूर्यम् रोहयद्दिवि विगोभिरद्रीमैरयत् इन्द्रम् वो विश्वतस्परिहवामहे जनेभ्यः अस्माकमस्तु केवलः या आन्तरिक्षमतिरन्मदे होमस्य रोचना इन्द्रो यदभिनन्दनम् उद्गाजङ्गीरोऽभ्याविष्कृण्वन् गुहासनीः अर्वाञ्चम् नुदेवलम् इन्द्रेण रोचनादिवो गृहानि दृंहितानि च
स्थिराणि नवराणुदे अपावोर्मिर्मदन्निवस्तोमरिन्द्राजिराजते विजयमदाराजिणो इन्द्रेण संहिरक्षते तञ्जग्मानो अविभ्युषा मन्दोपरमानवच्चसा अनवन्यैरभिद्योभिर्मखः सहस्मदर्जति गणेरिन्द्रस्य काम्यैः आदहस्पधा मनोर्गर्भत्वमेरिरे दधानानामयज्ञम् इन्द्रोदधीचो अस्तभिर्वृत्राण्यप्रतिष्कुतः जघाननवतीर्नव इच्छन्नश्वस्य यच्छपर्वतेष्वपश्रितम् तद्वीडच्छर्यणावति अत्राह घोरमन्मतनामत्वष्टोरपीज्यम् इत्था चन्द्रमसो गृहे वाचमष्टापादीमहम् नवस्रग्निमृतस्पृशम् इन्द्रात्परीतन्वम् ममे अनुत्वारोदसी उभे कक्षमाणमसमेताम् इन्द्र यद्दस्युहाभावः उत्तिष्ठन्नो जसा सह पीत्तीशिप्रे अवेपजः सोममिन्द्रचमूसुतम् बिन्धि विश्वा अपद्दिषः परिबाधो जहीवृधाः वसुस्पार्षम् ददाभार यद्वीराविन्द्रयस्थिरेत्पर्षादे पराभृतम् वसुस्पार्षम् ददाभार यस्य ते विश्वमानुषो भूरेर्दत्तस्य वेदति वसुस्पार्षम् ददाभार प्रथम् राजम् चर्षणीनामिन्द्रम् स्तोतानव्यम् गीर्भिः नरम् ममङ्घिष्ठम् यस्मिन्नुत्थानिरण्यन्ति विश्वानि च श्रवस्या अपामवो न समुद्रे तम् सुष्टुत्याविवासे ज्येष्ठराजम्भरे कृत्नम् महावाजिनम् सनिभ्याः अयमूते समातसि कपोतरिव गर्भाधिम् वचस्तच्छिन्नवोहसे स्तोत्रम् राधानाम् पदे गिर्वाहो वीरस्य विभूयस्तु सुहृदाः ऊर्ध्वस्तिष्ठानभूतरेऽस्मिन् वाजे शतग्रतो समन्येषु प्रवावहै प्रणेतारम् वस्य अच्छाकर्तारम् ज्योतिः समत्सु सासह्वाम् संविधामित्रान् स नः पद्भिर्वारयाति स्वस्ति नावापूर्वभूतः इन्द्रो विश्वा अतिद्विषाः सत्त्वन्न इन्द्रराजेभिर्दशस्या च गातुजा च अच्छाचलः सुम्नन्नेषि तमिन्द्रम् वाचयामसि महे वृत्राय हन्तवे सवृषावृषभो भूतले इन्द्रस्तदामने कृतवो ज्येष्ठः समलेहितः यम्नी श्लोकी च सौम्यः गिरावज्रो न सम्भृतस्तवदो अनपच्युतः अवक्षरिष्वो अस्त्रेतः इन्द्रमिन्गातिरो बृहदिन्द्रमट्टेभिरक्षिणाः इन्द्रम् वाणीरलोषसा इन्द्रनिर्धरिजोस्तजा संविश्ल आवचो युजाः इन्द्रो वज्रीरण्यजाः इन्द्रो दीर्घाय रक्षस आसूर्यम् दोहयद्दिवि नियोभिरद्रीमैरयत् आयाहि सुषोमाहित इन्द्र सोमम् विवाजिमाम् एदम् बलिहिस्ततो मम आत्वा ब्रह्मयुजाहरि वहतामिन्द्रकेशिनाः उपब्रह्माणि न शृणो ब्रह्माणस्त्वा वयम् युजासो मपामिन्द्रसोमिनाः सुतावन्तो हवामहे युञ्जन्ति व्रध्रमरुषम् चरन्तम् परितस्थुषाः रोचन्ते रोचनादिवि युञ्जन्त्यस्य काम्या हरि विपक्षसारथे शोणाः धृष्टो निर्वाहसा केतुम् कृण्वन्न केतवे पेशोः मर्या अपेशसे समुषद्भिरजायथाः उदत्यम् जातवेदसम् देवम् वहन्ति केतवाः दृशे विश्वाः जयसूर्यम् अपत्येतायवो यथा नक्षत्रायम् त्यक्तुभिः सूराय विश्वचक्षसे अदृष्टन्नस्य केतभो विरश्मजो जनाम् अनु
भ्राजन्तो अग्नयो यथा तरणिर्विश्वदर्शतो ज्योतिष्कृतदितोरिया विश्वमाभाधिरोचना प्रत्यङ्गेवानाम् विषः प्रत्यङ्गुदेशमारोषीः प्रत्यङ् विश्वम् स्वदृशे येनाः पावकचक्षसाभुरण्यन्तम् जनाम् अनु संवरुण पश्यति विद्यामेषेरस्पृत्वहर्मिमाहानो अक्तुभिः पश्चञ्जन्माहानि सूर्या सप्तत्वाः हरितो रथे वहन्ति देवसूर्या शोचिष्केः संविचक्षणम् अयुक्तसप्तशुन्ध्युवः सूरो रथस्य नप्त्याः ताभिर्यातिष्वयुक्तिभिः अभित्वावच्चसा गिरस्सिञ्चन्ति राचरण्यवाः अभिवत्सन्नधेनवाः ता अर्षन्ति शुभ्रियः पृञ्चन्तेर्वच्चसा प्रियः जातम् जात्रीर्यथा हृदा वज्रावसाध्यः केत्तिर्म्रियमाणमाहार मह्यमायुद्धृतम् वजाः आयङ्गोः पृष्टिरक्रमेतसदन्मातरम् पुरः पितरम् च प्रयन् स्वाहा अन्तश्च रतिरोचना अश्च प्राणादपानतः व्याख्यन्महिषः स्वाहा त्रिंशद्धामाविराजति वाक्पतङ्गो आशिश्रयत् प्रतिवस्तोरहद्युभिः यच्छक्रावाच मरुहन्नन्तरिक्षम् निशासथा सन्देवा आमदन् मृषाः शक्रोवाच मधृष्टो अधृष्णुहि मम्हिष्ट आमधर्दिवि शक्रोवाच मधृष्णुहि धामधर्मम् विराजति विवादम् परिहिलासनम् तम् वो दस्ममृदेशहम् वसो मन्दानमन्धसः अभिवत्सन्नस्वसरेषु धेन व इन्द्रम् गीर्भिर्न वामहे दुक्षम् सुदानम् तवीषेभिरावृतम् गिरिन्न भूर्भोजसम् क्षुमन्तम् वाजम् शतिनम् सहस्रिणम् मक्षूगोमम् तवीमहे तत्त्वायामि सुवीर्यम् तद्ब्रह्म पूर्वचित्तये येनायतिभ्यो भृगवेहने हितेन प्रस्कण्वमावीथा येनाः समुद्रवसृजो महीरवस्तरिन्द्रवृष्णीदेशवाः सत्यस्वो अस्य महिमानसन्नशेषम् क्षोणीरचक्रदे कन्नव्यो अतदीनाम् दुरोलीणीतमद्याः न हीन्नस्य महिमानमिन्द्रियम् स्वगृणन्त आनशो कदुस्तुवन्तरतयन्त देवतर्षिः को विप्रवोहते कदाहवम् मघवन्निन्द्रसुन्वतः कदुस्तुवत आगमः अभिप्रवः सुराधतमिन्द्रवच्च यथा विदे योजरितृभ्यो मघवः पुरोवधुः सहस्रेणेव शिक्षति शतानीः केव प्रतीकानि दृष्टो जाहन्ति वृत्राणि दाशुषेः गिरेणेव प्ररसास्य बिन्विरे दत्तानि पुरोभोजतः प्रदर्शतम् सुराधसर्पच्चाः शक्रमभीष्टाये यस्तुन्वतेस्तु वते काम्यम् वसु सहस्रेणेव मुह्यते शतानीः काहेतयोः अस्य दुष्टराजिन्द्रस्य समिषो महीः गिरिर्न भुज्मा मघवत्स्वपिन्वते विदीम् सुदामन्दिरः अयम् गत्वा सुतावन्त आपो न वृत्तवर्षिणः पवित्रस्य प्रस्रवणेषु वृत्रहन् परितोतार आसते स्वरम् चित्वा सुतेन रोपसो निरेकमुखिनः कदा सुतन्त्रेषाणवोकागम इन्द्रस्वब्दीव वंसगः कण्वेभिर्धिष्णवाधिषद्वाजम् वर्षिसहस्रिणम् विषङ्गरोपम् मघवन्विचर्षणे मक्षू गोमन्तमीमहे कैम् वेदसुतेन चापिबन्तम् कद्वयो दधे अयम् यः पुरोभिभेदत्योजसा मन्दानः क्षिप्यन्धतः दानामृगोणवारणः पौरुत्राचरथम् दधे न किष्टानि यमदासुते गवो महांश्चरस्योजसा यभुग्रः सन्ननिष्ठितस्थिरोरणाहार संस्कृतः गिरिस्तोतुर्मघवः शृणमद्धवम् नेन्द्रो जोषत्यागमत
विश्वाप्रतना अभिभूतारम् नरम् सजोस्तदक्षुरिन्द्रम् जयनुश्च राजसे कृत्वा वरिष्ठम् वर आमुरिमुतोऽग्रमो ज्येष्ठम् तपसन्तरस्मिनम् समीम् रेभासो अस्मरन्निन्द्रम् सोमस्य पीतये स्वर्पतिम् यदीम् व्रते धृतव्रतो ह्योजसा समूतिभिः नेमम् नमन्ति चक्षसामेषम् विप्राभिस्वरा सुरीतयो वो अद्रुहो विकर्णेतरस्मिनः समृक्वभिः तमिन्द्रम् जोहवीमि मघवानमुग्रम् सत्रादधानमप्रतिष्कुतम् शवांसि मम्भिष्टो गीर्भिराजयज्ञिनो वर्तद्राजेनो विश्वासुपथाः कृणोतु वज्री यायिन्द्रभुज आभरस्पर्वाम् असूरेभ्यः स्तोतारमिन्मघवन्नस्य वर्धजते चत्वे रक्तवर्षिषः यमिन्द्रदधिषेत्तमस्मम् गाम् भागमव्ययम् यजमाने संवति दक्षिणावति तस्मिन् दन्धे हिमापणौ इन्द्रो मदायवावृधे शवासे वृत्रहानिभिः तमिन्महत्स्वाजिषूते भर्मे हवामहे सवाजेषु प्रणो विशत् असिहिमीरशेन्योति भूरि परादधिः अशीतभ्रस्य यद्वृधो यजमानाय शिक्षसि संवरते भूरि देवसु यदुदीरत आजयो धृष्टवे धीयते धनाः यक्ष्वामदच्युता हरिकम्भनः कम्बसौ दधोऽस्मान्निन्द्रवसौ दधः मदे मदेहिनो दलिरुयूथागवाः मृजक्रतोः सङ्ग्रेभाय पुरुषतोभाय हस्त्यावसुहिराय आभारा मादयस्वसुते दशाशवसे शूरराधसे विद्माहित्वा पुरोवसोपकामान्तसृग्महेतानो विताभवा एते त इन्द्रजन्तवो विश्वम् पुष्यन्ति वार्यम् अन्तर्हिक्षो जनानामर्यो वेदो अदाशुषाम् तेषाम् नो वेदाभारा स्वरूपकर्तृमूतये सुदुघामिव गोदुघे जुहूमसिद्ध्यमिद्यमि उपनस्तवनागहि सोमस्य सोमपास्तिवा गोदारिद्रेवतो मदाः अथा ते अन्तमानाम् विद्यावसुमतीनाम् मानो अतिख्य आगहि शुष्मिन्तमन्नभूतये द्युम्निलम् पाहि जाग्रीविम् इन्द्र सोमम् शतग्रतो इन्द्रियाणि शतग्रतो जाते जनेषु पञ्चसु इन्द्रकाली आवृणे अगन्निन्द्रश्रवो बृहद्युम् नन्दधिष्वदुष्टरम् उत्ते सूक्ष्मम् तिरावति अर्वावतो नागह्यथो चक्रपरावताः पुलोको यस्ते अद्रिव इन्द्रे आगहि इन्द्रो अङ्गमहद्भयमभीषदपच्युच्यवत् स हि स्थिरो विदर्षणिः इन्द्रश्च मृळयादिनो ननः पश्चादघन्नशत् भद्रम् भावादिनः पुरः इन्द्र आशाभ्यस्पति सर्वाभ्यो अभयम् करत् जेता शत्रून्विचर्षणिः कयीम् वेदसुतेत चापिबन्तम् कद्वयोदधे अय्यः पुरोभिरत्योजसा मन्दानः क्षिप्यन्धसः दानामृगो नवाहारणः पुरुत्राचरथम् दधे न किष्टानि यमदासुते गमो महांश्चरस्योजसा यमुग्रस्सन्ननिष्ठितस्थिरोरणाय संस्कृतः यदि स्तोत्रम् मघवाशनवर्धवन्नेन्द्रो जोषत्यागमत् वयम् हत्वा सुतावन्तापो न वृत्तपरिहिणः पवित्रस्य प्रस्रवणेन वृत्रहन् परिस्तोतार आसते स्वरम् चित्वा सुतेन रोपसोऽधिरेकमुखिनः कदा सुतम् त्रिषाणवोकागम इन्द्रस्पब्दीर वंसरः कर्णे हृद्धिष्टयवाधिषद्वाजम् दर्शिसहस्रिणम् विजङ्गरूपम् मघवन्विचर्षणे मक्षू गोमन्तमीमहे श्रायम् तरिव सूर्यम् विश्वेदिन्द्रस्य भक्षत वसूनि जाते जनमानमोजसः प्रतिभागम् नदीधिम
अनर्षरातिम् वसुदामुपस्तु हि भद्राजिन्द्रस्य रातजाः स्वस्य कामम् विधतो नरोषति मनो दानाय चोदयन् बण्महादितोर्यबडादित्यमहादि महस्ते सतो महिमापालस्य ते धादेव महासि वत्सोर्यश्रवसा महासि सत्रादेव महासि महादेवानामसुर्यः पुरोहितो विभुज्योतिरदाभ्याम् उदुत्ये मधुमत्तमागिरस्तोमासरीरते सत्राजितो धनसा अक्षीतो तजो वाजयन्तो रथाजिव कण्वाजिव भृगवः सूर्याजिव विश्वमिद्धीतमादशो इन्द्रम् स्तोमेभिर्महयन्तायवः प्रियमेधासो अस्मरन् उदिन्वस्य दिञ्चतेन्द्रो धनम् न दिग्युषाः य इन्द्रो हरिवान्नदभन्दितम् रिपो दक्षम् दधाति सोमिनि मन्त्रमखर्वम् सुधीतम् सुपेशरसम् दधात जज्ञिरेष्वा पूर्वेश्च न प्रसीतरस्तरविनितय्य इन्द्रे कर्मणा भुवत् एवाश्यसि वीरयुरेवाशूर उत स्थिरः एवाते राध्यम् मनः एवारातिस्तूरीमघ विश्वेभिर्धानि धातृभिः अधाचिदिन्द्रमेधजा मोषब्रह्मेव तन्द्रविभो वाजानाम् पते वत्स्वाहा सुतस्य गोमतः एवाश्यस्य सुहृदाः विरक्षी गोमतीमहि पक्वाशाखानदाशुरे एवाहिते विभूतयभूतय इन्द्रमावते सद्यश्चित्सन्ति दाशुरे एवाह्यस्य काम्यास्तोममुक्तम् च शंस्याः इन्द्राय सोमपीतरे तन्ते वरम् गृणीम शीर्षणम् प्रत्युसाहसहिम् उलोककृत्नुमदिवो हरिश्रियम् येन ज्योतिम् शायवे मनावे च विवेदीथ अन्दानो अस्य बर्हिषो विराजति तदद्याचित्तमुक्थिनो नष्टुवन्ति पूर्वथा वृषपत्नीरमोजया दिवे दिवे तम् अभिप्रगायत पुरुहूतम् पौरुष्टुतम् इन्द्रनम् गेर्भिस्तविषमाविवासत यस्य दिवर्घसो बृहत्सो दाधार रोदसी गिरीम् वज्राम् अपस्वर्वषत्पना सराजसि पुरुष्टुतम् एको वृत्राणि जिघ्नसे इन्द्रजयित्राश्रवस्याः च यन्तवे वयमुत्वामपूर्यस्थूरम् न कच्चिदहम् तोमस्य वाः पाजे चित्रम् भवामहे उपत्वाकर्मन् नूतले सदोजुभोग्रश्च ग्रामजोधिषत् त्वामिध्यवितारम् वृमहे सखाय इन्द्रसादहसिम् यो न इदमीदम् पुरा प्रवस्याविनाय नमो वस्तुषे सखाय इन्द्रभूतले हर्यश्वम् सत्त्वादिम् चर्षणीतहम् सहिष्माजो अमन्दत आतुरसवायदिगव्यवश्यम् स्तोत्रभ्यो महराशरम् इन्द्राय सामगायत विप्राय बृहते गजत घर्मकृते विपश्चिते पुनस्य वे त्वमिन्द्राघोरसि त्वम् सूर्यमरोचयः विश्वकर्मा विश्वदेवो महासि बिभ्राजम् ज्योतिषास्मा आरगच्छोरोचरम् दिवः देवास्त इन्द्रसख्याय येमिरे तम् अभिप्रगायत पुरुहूतम् पौरुष्टुतम् इन्द्रम् येर्भ्यस्त विषमाविवासत यस्य दिवर्घसो बृहत्सो दाधार रोदसी गिरीम् वज्राम् अपस्वर्वृषत्पना सराजसि पुरुष्टुत एको रुद्राणि जिघ्नसे इन्द्रजयित्राश्रवस्याः च जन्तवे इमानुकम् भुवनासीषधामेन्द्रश्च विश्वे च देवाः यज्ञम् च नस्तन्वम् च प्रजाम् चादित्यैरिन्द्रः सहती क्लपाति
आदित्येरिन्द्रः सगणो मरुद्भिरस्माकम् भूत्वमिता तनूनाम् हत्वा देवा असुरान् यदायम् देवादेवत्ताभिरक्षमाणाः प्रत्यञ्चमर्कमानजम् जडीभिरादित्वधामीशिराम् पर्यपश्यन् अयावाजम् देवहीतम् सने मम देव शतहीमाः सुवीराः ये गयद्विदजदेव सुमत्ताय दाशुषे ईशानो अप्रतिष्कुत इन्दोः अङ्गा कदा मत्तमराधसम् पदाक्षुम्पमिव स्फुरत् कदा नः शुश्रवद्गिर इन्द्रो अङ्गा यच्छिद्धित्वा बहुभ्याहुतावाम् आविवासति उग्रम् तत्पत्यते शव इन्द्रो अङ्गा यइन्द्रसोमपातमो मदष्टविष्ठचेतति येनाहम् सिन्यात्रिणम् तमीमहे येनादशक्मयम् तम् स्वर्णरम् येनाः समुद्रमावीथातमीमहे येन सिन्धुम् महीरपोरसाम् इव प्रचोदयाः पन्थाः मृतस्य जातवेतमीमहे येन्द्रो गधिप्रियस्तत्राजितगोह्यः येन विश्वतः स्पृशः पतिर्दिवः अभिषत्य सोमपा उभे बभूथ रोदसी इन्द्रासि सुम्भतो वृधः पतिर्दिवः तम् हि षष्पतीनामिन्द्र दत्ता पुरामसि हन्तादस्योर्मनोर्वृधः पतिर्दिवः ये सुबन्धोः मदिन्तरम् सिञ्चवाध्वर्यो अन्धसः एवाहि वीरस्तव ते सदा वृधः इन्द्रस्थादर्हरीणान्नकिष्टे पूर्व्यस्तोतिम् उदाहरणम् शशवसानभन्दना तम्बो वाजानाम् पतिमहूमहिश्रवस्य वाः अप्रायुभिर्यज्ञेभिर्वा वृधेन्यम् एतोन्विन्द्रम् स्तवाम सखायस्तोम्यम् नरम् कृष्टीर्यो विश्वाः अभ्यस्ते गजिते अगोरुधाय कविषे जुक्षाय तस्म्यम् वचाः घृतात् स्वादीयो मधूरश्च वोचत यस्यामीतानि वीर्यानराधः पर्येतवे ज्योतिर्नश्रमभ्यस्ति दक्षिणा स्तुहीन्द्रम् यष्पवदनोर्म्यम् वाजिनम् यमम् अर्योगयम् मम्भमानम् विदाशुषे एवानो नमुपस्तु हि वैयष्पदशर्मम् यमम् सुविद्वाम् सञ्चकृत्यम् चरणीनाम् वेत्थाहिरतीनाम् वज्रहस्तपरिव्रजम् अहरः शुन्धुः परिपदामिव पनोतिः सुन्वक्षयम् परीणसः सुन्वानो हिष्माय जत्प्रभर्दिशो देवानामभद्विषाः सुन्वानयित्सेषा सतिसहस्राः वाद्यवृतः सुन्वानायेन्द्रो ददात्याभुवम् रजिन्ददात्याभुवम् मोषुवो अस्मदभितानि पुंस्यासना भुवन् यम्नानि मोदजारिषु तस्मत्पुरोदजारिषु यद्वश्चित्रम् युगे युगे नम्यम् घोषादमर्त्यम् अस्मासु तन्मरुतो यच्च दुष्टरम् धृता यच्च दुष्टरम् अग्निम् होतारम् मन्येदास्वम् तम् वसुम् सूनुम् सहतो जातवेदसम् विप्रन्न जातवेदसम् यवोर्ध्वयास्मध्वरो देवो देवाच्या कृपा घृतस्य विभ्राष्टिमनो वष्टिशोचिषा जुह्वानस्य सर्पिषाः यज्ञैः सम्मिश्राः पृषतीभिर्वृष्टिर्यामन् शुभ्रासो अञ्जिषु प्रिया उदा आसद्याः बर्हिर्भारतस्य सूरवः पोत्रादा सोमम् दिवता दिवो नरः आमक्षिदेवा इह विप्रयक्षी चोषङ्गोदर्यदायोनिषु प्रतीवीः प्रस्थितम् सोम्यम् मधुराग्निधात्तव भागस्य त्रिप्रुहि एषस्य तम्बो नम्रवर्षदस्रोदप्रतिवीमाह्पोर्हितः तुभ्यम् सुतोमघवम् तुभ्यमाभृतस्तमस्य ब्राह्मणा तव त्रिपद्वीवा
यमपूर्वमहूवेतमिदम् हूवेसेदुहं यो दधिर्यो नाम पच्यते अध्वर्युभिप्रस्थितम् सौम्यम् मधुगोत्रात् सोमम् द्रविणोदः पिब ऋतुभिः स्वरूपकर्तृमूतरे सुदुघाविव गोदुभे युगोमधिञ्ज विद्यवे उपनस्तवनागहि सोमस्य गोमपाः पिब गोदायन्द्रेवतो मदाः अथा ते अन्द्रमानाम् विद्यामसुमतीनाम् मानो अतिख्य आगहि परे हि विग्रहवस्त्रमिन्द्रमम् वृक्षाविपष्टितम् यस्ते सखिभ्य आवरम् उत ब्रुवन्तु नो निदो निरन्यतश्चिदागत तथा इन्द्र युद्धुवाः उतरस्तु भगान् अयर्वोचेयुर्दस्म कृष्टजाः श्यामेदिन्द्रस्य शर्माणि ये माशुमाशवे भरयज्ञश्रियम् प्रमादनम् पतयन्मन्द्रयत्सखम् अस्य पीत्ताशतक्रतो घनो वृत्राणामभवः प्रावो वाजेषु वाजिनम् तन्त्वा वाजेषु वाजिनम् वाजयामश्चतक्रतो धनानामिन्द्रसातरे यो रायो निर्महान् सोपारस्तम् मतः सखा तस्मादिन्द्राय गायत आत्मेतानिषीदयेन्द्रमभिप्रगायत सखाय गोपवाहसः पुरोतमम् पुरोणावीशानम् वारजाणाम् इन्द्रम् सोमे सखाः सुते सखानो योग आभूवत्सराजे सपुरन्ध्या गमद्वाजेभिदासदाः यस्य संस्थेन बृण्वते हरी समत्सु शत्रवः तस्मादिन्द्राय गायत सुतवाम्ने सुतादिपेषु च योजन्ति वीतरे सोमाः सोदध्याः शिरः त्वम् सुतस्य पीतरे सद्यो वृद्धो अजायथाः इन्द्रज्येष्ठ्याय सुक्रतो आत्मा विशन्त्वाशवः सोमाः स इन्द्रगिर्वणः छन्दे सन्तु प्रचेतसे त्वाम् स्तोमाः अविवृधन्वामुक्ताशतक्रतो त्वाम् वर्धन्तु नो गिराः अक्षीतोजस्तने दिवम् वाजमिन्द्रः सहस्रिणम् यस्मिन् विश्वादिपंस्याः मानो मर्ताः अभिद्रोहम् नूनामिन्द्रगिर्वणः ईशानो यवयावधाम् युञ्जन्ते प्रध्नमरुषञ्चरन्तम् परितस्थुषाः रोचन्ते रोचनादिवि युञ्जन्तस्य काम्या हरि विपक्षधारथे शोणाः धृष्टोऽनुवाहसा केतुम् कृण्वन्न केतवे पेशो मरिजापेशसे समुषद्भिरजायथाः आदः स्वधामनुपुनर्गर्भत्वमेरिरे दधानानामयज्ञम् ीलुचेदारुशक्तिभिर्गुहाजिन्द्रवह्निभिः अविन्दपुस्त्रिजानो देवयन्तो यथाः मतिमच्छाः विदत्त्वातुम् गिराः महामानोषतः श्रुतम् इन्द्रेण संहिरक्षसे सञ्जग्मानो अभिभ्युषा मन्दोदरमानवर्जता अनवर्त्यैरभिद्योभिर्मखः सहस्वदर्जति गणेन्द्रस्य काम्यैः अरः परिज्वन्नागहि दिवो वा रोचनादधि समस्मिन्द्रञ्जते गिराः इतो वा सातिमीमहे दिवो वा पार्थिवादधि इन्द्रम् महो वा रजसः इन्द्रनिर्गाधिरो बृहदिन्द्रवर्गेभिरर्क्याः इन्द्रम् वाणीरनोषधा इन्द्रयुद्धयोस्तचा सम्मिश्र आवतो युजाः इन्द्रो वज्रीः अन्यराः इन्द्रो दीर्घाय रक्षस आसूर्यम् रोहयद्दिवि विगोभिरग्रीवैरयत् इन्द्रवाजेषु नोपसहस्रप्रधरेषु च उग्र उग्राभिरूतिभिः इन्द्रम् वयम् वाहासर इन्द्रमर्भे हवामहे
युजम् वृत्रेषु वज्रिणम् सनोषन्नमुञ्चरुम् तत्रादावन्नपाहृधि अस्मभ्यमम्रजिष्कुतः तुञ्जे तुञ्जे उत्तरे स्तोमा इन्द्रस्य वज्रिणाः बलिन्धे अस्य सुष्टुतिम् वृषाः यूथे वंसगः कृष्टीरीयत्योजधा ईशानो अप्रजिष्कुतः एकश्च ऋषीणाम् मधूनामिरज्यति इन्द्रः पञ्चक्षितीनाम् इन्द्रम् वो विश्वतस्परिहवामहेभ्यः अस्माकमस्तु केवलः येन्द्रसानसिम् वयम् सचित्तारम् सदासहम् परिशिष्टभूतये भरात् निजेन मुष्टिहत्यजानिवृत्रारुणधामहे कोतासोऽन्यर्वता इन्द्रकोतासा वयम् वज्रम् घनादधीमहि जयेमहि युधिस्पृधाः वयम् शूरेभिरस्त्रिभिरिम् दत्तयाः युजा वयम् सा सह्याम प्रतन्यतः महान्द्रः परश्च नमाहित्वमस्तु वज्रिणे जौर्न प्रथिनाशवाः समोहे वायाचतरस्तोकस्य सनीतौ विप्रासोमाधियायवाः यः कक्षिः सोमपातरमः समुद्रजीवन्मते उर्वीरापो न काकुदाः एवाह्यस्य सुहृदाः विरक्षी गोमदीमहि पक्वाशाखानदाशुषे एवाहिते विभूतयरूतय इन्द्रमावते सद्यश्चित्सन्ति दाशुषे एवाहिते विभूताम्यास्तोम इन्धम् च शंस्याः इन्द्राय सोमपीतरे इन्द्रे हिमत्स्यन्धसो विश्वेभिः सोमपर्वभिः महाभिष्टिरोजसा एवेनम् सृजता सुते मन्दिमिन्द्राय मन्दिरे चक्रिम् विश्वादिचक्राणे मत्स्वाशुचक्रमन्दिभिस्तोमेभिर्विश्वचर्षणे सदेष्वा असग्रमिन्द्रते गिरः प्रथित्वामुदहासता अजोषा वृषभम् पतिम् सञ्चोदय चित्रपर्वाग्राध इन्द्रवरेण्यम् असगिरिते प्रभु अस्मान्सु तत्र चोदयेन्द्रराजेन भस्मतः सुविद्युम्न यशस्मतः सङ्गोमादिन्द्रवाजवदस्मे पृथुश्रवो बृहत् विश्वायुर्धे ह्यक्षीणम् अस्मे देहि श्रवो बृहद्युम्नम् सहस्रसादमम् इन्द्रकाधिनीरिषाः वसोरिन्द्रम् वसोपतिम् गीर्भिर्गृणन्त ऋग्मयम् होमगन्धारमूतये स्तुते सूतेऽन्योकसे बृहद्बृहतये दरिः इन्द्राय सुषमर्चति